भव्यं च सर्वमेव शमस्तु नः। ॐ इयं या परमेष्ठिनी वाग्देवी ब्रह्म संशिता ययैव ससृजे घोरं तयैव शान्तिरस्तु नः। ॐ इमानि यानि पञ्चेन्द्रियाणि मनःषष्ठानि मे हृदि ब्रह्मणा संशितानि यैरेव ससृजे घोरं तैरेव शान्तिरस्तु नः। ॐ शन्नो मित्राशं वरुणाशं विष्णुशं प्रजापतिः शन्न इन्द्रो बृहस्पतिः शन्नो भवत्वर्यमा। ॐ शन्नो मित्राशं वरुणाशं विवस्वाञ्चमन्तकः उत्पादाः पार्थिवान्तरिक्षाः शन्नो दिविचराग्रहाः। ॐ शन्नो भूमिर्वेद्यमानाः शमुल्कानिर्हतं च यत् शं गावो लोहितक्षीराः शं भूमिरवतीर्यति। ॐ नक्षत्रमुल्काभिरतं शमस्तु नः शन्नो विचाराः शमुषं च वृत्याः शमुल्कादेशोपसर्गाः शमुनो भवन्तो। ॐ शन्नो ग्रहाः चान्द्रमसाः शमादित्यश्च राहुः शन्नो मृत्युर्धूमकेतुः शं रुद्रास्तिग्मतेजसः। ॐ शं रुद्राः शं वसवः शमादित्याः शमग्नयः शन्नो